तृतीयः पाठः वर्षाचित्रम्। अभिनयगीतं गायते, छात्राः अनुगायन्ते। छन्नं भिन्नं वर्षन्ति, वृक्षे वृक्षे वर्षन्ति। छन्नं भिन्नं वर्षन्ति, गेहे गेहे वर्षन्ति। छन्नं भिन्नं वर्षन्ति, मेघाः सततं वर्षन्ति। के वर्षन्ति? मेघाः वर्षन्ति। मेघाः कदा आधिक्येन वर्षन्ति? वर्षाकाले। प्रकृतिं पश्यतु। प्रकृतेः भावः परिवर्तमानः भवति। प्रकृतौ कदाचित् शैत्यम्, उष्णं, वृष्टिरपि सम्भवति। वर्षाकाले प्रकृतेः चित्रं पश्यतु। वर्षाकाले मेघाः सर्वत्र वर्षन्ति। तदानीं मयूराः सानन्दं नृत्यन्ति। भेकाः क्रों क्रों इति क्रोशन्ति। खगाः मृगाः च क्लिन्नाः भवन्ति। बालाः अङ्गणे सहर्षं क्रीडन्ति। जलाशयाः पूर्णाः भवन्ति। कृषकाः सामोदं कर्षन्ति। प्रकृतिः आर्द्रा हरिता च भवति।